ओम श्री महादेवताभ्यो नमो नमः। सहस्रीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभौम्य सदारत्वा अत्यधिशेषाङ्गुलं पुरुषजीवेदकं सर्वो यद्भूतमिच्छभयो उदामृतशेषाणः। ओम सहस्रीर्षा पुरुषः सहस्राक्ष सहस्रपाद सभौम्य सदारत्वा अत्यधिशेषाङ्गुलं पुरुषजीवेदकं सर्वो यद्भूतमिच्छभयो उदामृतशेषाणः यदन्येनाद्रोहति एतावान् समीमा अतोऽध्यायगुष्य पुरुषः पादवशेषा भूतानि उदास्यामृतं दिवि विपादवेगपुरुषः पादवशेः भवात्मनः अतो यस्य विक्रामद शासनासेऽभि अस्माद्धुराणजायत विराजभोगी पुरुषः अजातोच्चरिचिरा अचाभूतोपरः यपुरुषेण विषः एव यज्ञवतर्वता सनत्तस्यासिधाचो श्रीपयित्वसृद्विः सप्तास्या सम्प्रदेयः सप्तसमितकृताः देवा यज्ञन्तं प्राण अवधमरशं वशं तयज्ञपरिषि प्रोक्षन् पुरुषञ्जातमकृतः येन देवादयन्त साध्यार्हचे अस्माः यज्ञः पुरस्सामान्यतिरे नामिति